अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् याम् गतिं समवाप्नोति न तां ब्रह्मादयः सुरा सा अपराधोऽस्मि शरणं प्राप्तस्तां जगदम्बिके इदानीमनुकम्प्योऽहं यथेच्छसि तथा कुरु अज्ञानाद्विस्मृतेर्भ्रान्त्याय न्यूनमधिकं कृतम् तत्सर्वं क्षम्यतां देवी परमेश्वरी कामेश्वरि जगन्मातः सच्चिदानन्दविग्रहे ग्रहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी, परमेश्वरी। सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीम् यदक्षरं परिभ्रष्टं यद्भवेत् पूर्णं भवतु तत्सर्वं यदक्षरं परिभ्रष्टं मात्राहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं त्वत्र सादान्महेश्वरी यदत्र पाठे जगदम्बिके मया विसर्गबिन्द्वक्षरहीनमीरितम् तदस्तु सम्पूर्णतमम् प्रसादतः सङ्कल्पसिद्धिश्च सदैव जायता यन्मात्रा बिन्दुबिन्दुद्वितयपदपदद्वन्द्वर्णादिहीनम् भक्त्या भक्त्यानुपूर्वम् प्रसभकृतिवशाद् व्यक्तमौ व्यक्तमम् वा मोहादज्ञानतो वा पठितमपठितम् साम्प्रतम् ते स्तवेस्मिन् तत्सर्वम् साङ्गमास्ताम् भगवति वरदे கவியம் வா பிரசீ பிரதம் கேவி நமோஸ்து பிரதம் கேவி துவி நமோ